केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशान् वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जात्मिदं यत्र ह्यन्ते गच्छति महामते त्वेदेदे गजशब्दाङ्ख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यदखण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयो स्वामी गणाधीश्चत्तिते नित्यं प्रतिष्ठिता चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमृत्युर्ज तदैश्चर्यं तथैव च योगः शान्तिमयः सद्य प्राप्यते ब्रह्मणस्पति। तस्मातं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। इति मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रं समाप्तम्। केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद।
सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशान् वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जात्मिदं यत्र ह्यन्ते गच्छति महामते त्वेदेदे गजशब्दाङ्ख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यदखण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयो स्वामी गणाधीश्चत्तिते नित्यं प्रतिष्ठिता चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमृत्युर्ज तदैश्चर्यं तथैव च योगः शान्तिमय सद्य प्राप्यते ब्रह्मणस्पति। तस्मातं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। इति मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रं समाप्तम्। केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशान् वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं
वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जात्मिदं यत्र ह्यन्ते गच्छति महामते त्वेदेदे गजशब्दाङ्ख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यदखण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयो स्वामी गणाधीश्चत्तिते नित्यं प्रतिष्ठिता चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमृत्युर्ज तदैश्चर्यं तथैव च योगः शान्तिमय सद्य प्राप्यते ब्रह्मणस्पति। तस्मातं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। इति मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रं समाप्तम्। केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशान् वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जात्मिदं यत्र ह्यन्ते गच्छति महामते त्वेदेदे गजशब्दाङ्ख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यदखण्डं वैतुरीयकं
तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयो स्वामी गणाधीश्चत्तिते नित्यं प्रतिष्ठिता चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमृत्युर्ज तदैश्चर्यं तथैव च योगः शान्तिमय सद्य प्राप्यते ब्रह्मणस्पति तस्मातं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम् इति मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रं समाप्तम्। केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशान् वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जात्मिदं यत्र ह्यन्ते गच्छति महामते त्वेदेदे गजशब्दाङ्ख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यदखण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयो स्वामी गणाधीश्चत्तिते नित्यं प्रतिष्ठिता
चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमृत्युर्ज तदैश्चर्यं तथैव च योगः शान्तिमय सद्य प्राप्यते ब्रह्मणस्पति। तस्मातं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। इति मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रं समाप्तम्। केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशान् वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जात्मिदं यत्र ह्यन्ते गच्छति महामते त्वेदेदे गजशब्दाङ्ख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यदखण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयो स्वामी गणाधीश्चत्तिते नित्यं प्रतिष्ठिता चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमृत्युर्ज तदैश्चर्यं तथैव च योगः शान्तिमय सद्य प्राप्यते ब्रह्मणस्पति। तस्मातं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो
योगं दास्यति शान्तिदम्। इति मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रं समाप्तम्। केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। गणेशभजनं मुख्यं शान्तियोगप्रदं मतम् योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशान् वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जात्मिदं यत्र ह्यन्ते गच्छति महामते त्वेदेदे गजशब्दाङ्ख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यदखण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयो स्वामी गणाधीश्चत्तिते नित्यं प्रतिष्ठिता चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमृत्युर्ज तदैश्चर्यं तथैव च योगः शान्तिमयः सद्य प्राप्यते ब्रह्मणस्पति। तस्मातं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। इति मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रं समाप्तम्। केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते
तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशान् वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जात्मिदं यत्र ह्यन्ते गच्छति महामते त्वेदेदे गजशब्दाङ्ख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यदखण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयो स्वामी गणाधीश्चत्तिते नित्यं प्रतिष्ठिता चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमृत्युर्ज तदैश्चर्यं तथैव च योगः शान्तिमय सद्य प्राप्यते ब्रह्मणस्पति। तस्मातं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। इति मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रं समाप्तम्। केनोपायेन भुवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स
तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशान् वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जात्मिदं यत्र ह्यन्ते गच्छति महामते त्वेदेदे गजशब्दाङ्ख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यदखण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयो स्वामी गणाधीश्चत्तिते नित्यं प्रतिष्ठिता चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमृत्युर्ज तदैश्चर्यं तथैव च योगः शान्तिमय सद्य प्राप्यते ब्रह्मणस्पति। तस्मातं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। इति मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रं समाप्तम्। केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशान् वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना।
यस्माज्जात्मिदं यत्र ह्यन्ते गच्छति महामते त्वेदेदे गजशब्दाङ्ख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यदखण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयो स्वामी गणाधीश्चत्तिते नित्यं प्रतिष्ठिता चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमृत्युर्ज तदैश्चर्यं तथैव च योगः शान्तिमय सद्य प्राप्यते ब्रह्मणस्पति तस्मातं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम् इति मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रं समाप्तम्। केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशान् वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जात्मिदं यत्र ह्यन्ते गच्छति महामते त्वेदेदे गजशब्दाङ्ख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यदखण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं
तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयो स्वामी गणाधीश्चत्तिते नित्यं प्रतिष्ठिता चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमृत्युर्ज तदैश्चर्यं तथैव च योगः शान्तिमय सद्य प्राप्यते ब्रह्मणस्पति तस्मातं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम् इति मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रं समाप्तम्। केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशान् वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जात्मिदं यत्र ह्यन्ते गच्छति महामते त्वेदेदे गजशब्दाङ्ख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यदखण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयो स्वामी गणाधीश्चत्तिते नित्यं प्रतिष्ठिता चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमृत्युर्ज तदैश्चर्यं तथैव च
योगः शान्तिमय सद्य प्राप्यते ब्रह्मणस्पति। तस्मातं भज मन्त्रेण काक्षरेण महामुने, तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। इति मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रं समाप्तम्। केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते, तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। गणेशभजनं मुख्यं शान्तियोगप्रदं मतम्, योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने, य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशान् वेदेषु प्रवदन्ति तं, गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने, नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जात्मिदं यत्र ह्यन्ते गच्छति महामते, त्वेदेदे गजशब्दाङ्ख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यदखण्डं वैतुरीयकं, तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा, मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयो स्वामी गणाधीश्चत्तिते नित्यं प्रतिष्ठिता, चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमृत्युर्ज तदैश्चर्यं तथैव च, योगः शान्तिमय सद्य प्राप्यते ब्रह्मणस्पति। तस्मातं भज मन्त्रेण काक्षरेण महामुने, तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। इति मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रं समाप्तम्।
केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशान् वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जात्मिदं यत्र ह्यन्ते गच्छति महामते त्वेदेदे गजशब्दाङ्ख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यदखण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयो स्वामी गणाधीश्चत्तिते नित्यं प्रतिष्ठिता चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमृत्युर्ज तदैश्चर्यं तथैव च योगः शान्तिमय सद्य प्राप्यते ब्रह्मणस्पति। तस्मातं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। इति मुद्गलपुराणान्तर्गतं श्रीगणाधीशस्तोत्रं समाप्तम्। केनोपायेन भोवत्स योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तद्वदस्व जनार्दन। गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद।
सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने य आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतम्। ज्येष्ठराजं गणेशान् वेदेषु प्रवदन्ति तं गणाः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वैदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जात्मिदं यत्र ह्यन्ते गच्छति महामते त्वेदेदे गजशब्दाङ्ख्यं शिरस्तेन गजाननः। त्रिविधम्